हाँ, इदानीं पश्यन्तु, अत्र अस्ति बालकः किं करोति, बालकः खादति, है ना। द्वितीया विभक्ति विषये वयं चर्चां कर्तुम् इदानीम् अग्रे गच्छामः। द्वितीया विभक्ति तत्र भवन्तः जानन्ति एव, बहु सरलमस्ति, बहु कठिनं नास्ति। तत्र वयं किञ्चित् एकमेकं वाक्यं दृष्ट्वा दृष्ट्वा अग्रे चलामः। यथा बालकः किं करोति, बालकः खादति। बालकः किं खादति, बालकः फलं खादति। बालकः किं खादति, बालकः फलं खादति। अग्रे पश्यन्तु, इदानीं सैनिकः किं करोति, सैनिकः रक्षति। सैनिकः कं रक्षति, सैनिकः भारतदेशं रक्षति। तो भारतदेशः, भारतदेशं, प्रथमा विभक्तौ पदानि सन्ति, वयम् एतेषां परिवर्तनं कुर्मः द्वितीया विभक्तौ। अर्थात प्रथमा विभक्ति के पद दिए हैं, इनको हम सब द्वितीया विभक्ति में शब्दों को बदलेंगे। जैसे पाठः, पाठम, श्लोकः, श्लोकम, मंत्रः, मंत्रम, ग्रंथः, ग्रंथम, विषयः, विषयम, अध्यायः, अध्यायम, ग्रामः, ग्रामम, आपणः, आपणम, है ना। प्रकोष्ठः, प्रकोष्ठम, अग्रे विदेशः, विदेशम, अग्रे देवालयः, देवालयम, अग्रे पश्यन्तु विद्यालयः, विद्यालयम, अग्रे अस्ति वित्तकोशः, वित्तकोशम। समीचीनमस्ति। इदानीं पश्यन्तु, अत्र एकवारं पुनः भवन्तः पश्यन्तु, अत्र किमस्ति, बहु सरलमस्ति। यथा पाठः अस्ति तर्हि पाठं, परिणामं भवन्तः पश्यन्तु, परिणामः कीदृशः एतत्, है ना। यथा पश्यन्तु, पाठः पाठं, श्लोकः श्लोकं, मन्त्रः मन्त्रं, ग्रन्थः ग्रन्थं, है ना। प्रश्नः प्रश्नं, विषयः विषयम्, अध्यायः अध्यायं। तत्र अग्रे अस्ति, यथा ग्रामः ग्रामम्, आपणः आपणं, प्रकोष्ठः प्रकोष्ठं, है ना। विदेशः विदेशम्, अग्रे विद्यालयः विद्यालयम्, अग्रे किमस्ति, वित्तकोशः वित्तकोशम्। अत्र तत्र अर्थमपि भवन्तः ज्ञातुं शक्नुवन्ति। अहं वदामि, यत्र कुत्रापि काठिन्यम् अस्ति चेत् तत्र भवन्तः पश्यन्तु। यथा तत्र अस्ति किं, कश्चन शब्दः अस्ति, तस्य अर्थं भवन्तः इच्छन्ति। यदा तत्र वित्तकोशः इत्युक्ते बैङ्क्, वित्तकोशः इत्युक्ते बैङ्क्। फिर तत्र किमस्ति, देवालयः इत्युक्ते देवालय, मन्दिर भवति। हाँ, प्रकोष्ठः इत्युक्ते कमरा, प्रकोष्ठः इत्युक्ते कमरा। और आपणः इत्युक्ते बाजार, आपणः का मतलब बाजार। और अन्यत् सर्वं सरलमेव अस्ति। भवन्तः यदि न जानन्ति अर्थं तो पृच्छन्तु, अहं वदामि। कश्चन शब्दः अस्ति वा यस्य भवन्तः अर्थं न अवगच्छन्ति, प्रष्टुं शक्नुवन्ति। अथवा अग्रे चलामः। अत्र स्पष्टमस्ति, चलामः वा? चलतु, सुन्दरं सुन्दरम्। इदानीं वयं वाक्यरचनां कुर्मः, वाक्याभ्यासः। द्वितीया विभक्तौ वयं वाक्यरचनां कुर्मः। द्वितीया विभक्ति में आइए उदाहरण के माध्यम से हम लोग सीखते हैं। जैसे देवः अस्ति, बालकः नमति। तो बालकः देवं नमति, बालकः कं नमति, बालकः देवं नमति, ऐसा। अग्रे अस्ति आपणः अस्ति, बालिका गच्छति, आपणः अस्ति, बालिका गच्छति। तो किं भविष्यति, बालिका आपणं गच्छति, बालिका आपणं गच्छति। पुनः रोटिका अस्ति, युवकः खादति। तृतीयं वाक्यमस्ति, रोटिका अस्ति, युवकः खादति। द्वितीया विभक्तौ किं भविष्यति, युवकः रोटिकां खादति। प्रश्नः करणीयः चेत्, यदि प्रश्न करना है तो युवकः कां खादति, युवकः रोटिकां खादति। स्त्रीलिंग में काम ऐसा करके द्वितीय विभक्ति में प्रश्न होता है, और पुल्लिंग में कम कम करके द्वितीय विभक्ति में प्रश्न होता है, ऐसा। इदानीं गीतम् अस्ति, माता गायति, माता गीतं गायति। माता किं गायति, माता क्या गाती है, माता गीतं गायति। अग्रे श्लोकः अस्ति, शिक्षकः वदति, शिक्षकः श्लोकं वदति। शिक्षकः कं वदति, शिक्षकः श्लोकं वदति।
अग्रे इसी प्रकार एक वाक्य और है, पश्यामः वयं भ्रातरस्य भगिन्यः पश्यन्तु, भोजनम अस्ति भगिनी पचति, और भगिनी भोजनम पचति। भगिनी किम पचति, बहन क्या पकाती है, क्या बनाती है, तो भगिनी भोजनम पचति, भगिनी भोजनम पचति। अग्रे पश्यन्तु, पुस्तकम अस्ति छात्रः पठति। अगला वाक्य है, पुस्तकम अस्ति छात्रः पठति, छात्रः पुस्तकम पठति, छात्रः, है ना, किं पठति, छात्रः पुस्तकं पठति। अस्तु, चलतु इदानीम् अत्र एकः कश्चन अभ्यासं कारयतु। एतत् द्वितीयाविभक्तौ अभ्यासं कुर्वन्तु। कः करिष्यति, एकः कश्चन करोतु। हाँ, धैर्य वदतु, आरभ्य धैर्यः वदति, अनन्तरं। देवः अस्ति बालकः नमति, बालकः देवं नमति। आपणः अस्ति बालिका गच्छति, बालिका आपणं गच्छति। रोटिका अस्ति युवकं खादति, युवकः रोटिकां खादति। गीतम् अस्ति माता गायति, माता गीतं गायति। श्लोकः अस्ति शिक्षकः वदति, शिक्षकः श्लोकं वदति। भोजनम् अस्ति भगिनी पचति, भगिनी भोजनं पचति। पुस्तकम् अस्ति छात्रः पठति, छात्रः पुस्तकं पठति। धन्यवाद महोदय। समीचीनं समीचीनम्। अस्तु अस्तु, चलतु इदानीं। हाँ, वदतु वदतु वदतु। देवः अस्ति बालकः नमति, बालकः देवं नमति। आपणः अस्ति बालिका गच्छति, बालिका आपणं गच्छति। रोटिका अस्ति युवकः खादति, युवकः रोटिकां खादति। गीतम् अस्ति माता गायति, माता गीतं गायति। श्लोकः अस्ति शिक्षकः वदति, शिक्षकः श्लोकं वदति। भोजनम् अस्ति भगिनी पचति, भगिनी भोजनं पचति। अस्ति छात्रः पठति, छात्रः पुस्तकं पठति। अस्तु, समीचीनमस्ति, धन्यवादः। चलतु, इतोपि इदानीं कः अस्ति, कश्चन वदति, एकः इतोपि। इच्छा अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः। अहं वदामि। हाँ, श्लोक वदतु। देवः अस्ति बालकः नमति, बालकः देवं नमति। आपः अस्ति बालिका गच्छति, बालिका गच्छति। रोटिका युवकः खादति, युवकः रोटिकां खादति। गीतम् अस्ति माता गायते, माता गीतं गायते। श्लोकः अस्ति शिक्षकः श्लोकं वदति। भोजनम् अस्ति भगिनी पचति, भगिनी भोजनं पचति। पुस्तकम् अस्ति छात्रः पठति, छात्रः पुस्तकं पठति। चलतु अग्रे चलामः। म्यूट् कुर्वन्तु, पर्याप्तमस्ति। अन्येषां नाम अहं पुनः वदामि। येषां नाम इदानीं न उक्तं तेषां नाम अग्रे वदामि अहं। द्वितीयचक्रे तेषां नाम अहम् अग्रे वदामि। इदानीम् अग्रे चलामः। इदानीं पश्यन्तु भवन्तः, सुरेशः, आइए हम लोग देखते हैं, द्वितीया विभक्ति में अभ्यास करते हैं। सुरेशः कार्यालयः गच्छति। अत्र प्रथमा अस्ति कार्यालयः। यदा वयं द्वितीया विभक्तौ कुर्मः तदा कार्यालयम् इति भवति। अतः सुरेशः कार्यालयं गच्छति। प्रश्नः भवति, सुरेशः कुत्र गच्छति? तो सुरेशः कार्यालयं गच्छति। अग्रे, सुरेशः कुत्र गच्छति? सुरेशः आपणं गच्छति। आपणः आपणम्। एवं प्रकारेण सुरेशः कुत्र गच्छति? सुरेशः प्रकोष्ठं गच्छति। प्रकोष्ठः प्रकोष्ठम्। अग्रे एकं वाक्यम् इतोपि। द्वितीय विभक्ति क्यों है? द्वितीय विभक्ति क्यों है? हाँ, प्रथम विभक्ति क्यों नहीं? हाँ, पुनः पृच्छतु। द्वितीय विभक्ति क्यों है, प्रथमा विभक्ति में क्यों नहीं है? हाँ, अत्र द्वितीया विभक्ति एव अस्ति न। सुरेशः विद्यालयं गच्छति। यदा वयं गमनक्रियां कुर्मः, यदा गमनक्रिया भवति तदा वयं कुत्र गच्छामः, कहाँ जाते हैं? तो विद्यालयं गच्छामः। यदा कर्म अस्ति न अस्माकं, सुरेशस्य कर्म अस्ति,
तस्य विद्यालयः, उसका विद्यालय। तो यत्र कर्मः तत्र द्वितीया, यत्र तत्र भवन्तः जानन्ति एव, यथा सुरेशः विद्यालयं गच्छति, वहाँ पे सुरेश का जाना जो क्रिया है, सुरेश का कर्म यहाँ पे विद्यालय है, और कर्म में हमेशा द्वितीय विभक्ति हम लोग करते हैं। ऐसा स्पष्टमस्ति? अस्तु महोदय एक प्रश्न है। हरि ओम। हाँ धैर्य एक क्षणं। सुमित स्पष्टमस्ति खलु? अस्तु हाँ धैर्य पृच्छतु भवान्। महोदय महोदय आपणः और प्रकोष्ठः इत्युक्ते? हाँ आपणः इत्युक्ते बाजार, प्रकोष्ठः इत्युक्ते कमरा। आपणः हाँ अस्तु चलतु। महोदय प्रकोष्ठः कमरा भवति, प्रकोष्ठः इत्युक्ते कमरा। ऐसा कमरा सुरेशः बीच में ना बोल। विद्यालयं गच्छति। सुरेशः कुत्र गच्छति? सुरेशः विद्यालयं गच्छति। यत्र सुरेशः अग्रे इतोपि एकं वाक्यं पश्यामः। सुरेशः वित्तकोशं गच्छति। अत्र प्रथमा विभक्तौ अस्ति एव पूर्वमेव, द्वितीया विभक्तौ वयं परिवर्तनं कुर्मः, तदा अस्माकं वाक्यं शुद्धं भविष्यति। फिर हमारा वाक्य शुद्ध हो जाएगा। सुरेश विद्यालय जाता है, सुरेश वित्तकोश बैंक जाता है, तो सुरेशः विद्यालयं गच्छति, सुरेशः वित्तकोशं गच्छति, ऐसा वाक्य बनेगा। चलतु एकं वाक्यम् इतोपि अस्ति। सुरेशः कुत्र गच्छति? सुरेश कहाँ जाता है? सुरेशः पुस्तकालयं गच्छति। सुरेशः कुत्र गच्छति? सुरेशः पुस्तकालयं गच्छति। सुरेशः चिकित्सालयं गच्छति। सुरेशः कुत्र गच्छति? सुरेशः चिकित्सालयं गच्छति, है ना? चिकित्सालयं गच्छति। अस्तु चिकित्सालयम् इत्युक्ते भवति हॉस्पिटल भवति, पुस्तकालय इत्युक्ते भवति लाइब्रेरी। आङ्ग्लभाषायां लाइब्रेरी भवति न, तो पुस्तकालय। वित्तकोश इत्युक्ते बैंक भवति, बैंक। भवन्तः ज्ञातवन्तः खलु? चलतु इदानीम् अभ्यासाय। अस्तु अस्तु इदानीम् अभ्यासः कः अभ्यासं कर्तुं शक्नुवन्ति? इदानीं भवान् उक्तवान् आसीत्, इदानीम् आरम्भे अभिषेकः वदिष्यति। अभिषेकः वदतु। अभिषेक। आं महोदय। सुरेशः कुत्र गच्छति?